देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते सप्तम स्कंधे अथ एकादशो अध्यायः। श्रीशुकोवाच। श्रुत्वेहितं साधु सभासभाजितं महत्तमाग्रण्य उरुक्रमात्मनः युधिष्ठिरो दैत्यपतेर्मुदायुतः पप्रच्छ भूयस्तनयं स्वयंभुवः। श्री युधिष्ठिर उवाच। भगवन् श्रोतुमिच्छामि नृणां धर्मं सनातनं वर्णाश्रमाचारयुतं यत् पुमान् विन्दते परं। भवान् प्रजापतेः साक्षात् आत्मजः परमेष्ठिनः सुतानां सम्मतो ब्रह्मस्तपोयोगसमाधिभिः नारायणपरा विप्रा धर्मं गुह्यं परं विदुः। करुणाः साधवाः शान्तास्त्वद्विधान तथा परे। श्री नारद उवाच। नत्वा भगवते जाये लोकानां धर्महेतवे वक्ष्ये सनातनं धर्मं नारायणमुखात् श्रुतं। योऽवतीर्यात्मनोंशेन दाक्षायण्यां तु धर्मतः लोकानां स्वस्तयेध्यास्ते तपोवद्रिकाश्रमे। धर्ममूलं हि भगवान् सर्ववेदमयो हरिः स्मृतं चातद्विदां राजन्येन चात्मा प्रसीदति। सत्यं दया तपः शौचं तितिक्षेक्षा समोदमः अहिंसा ब्रह्मचर्यं च त्यागः स्वाध्याय आर्जवं सन्तोषः समुद्रकसेवा ग्राम्यो परमः शनैः नृणां विपर्ययेक्षा मौनमात्मविमर्शनम् अन्नाद्यादेः संविभागो भूतेभ्यश्च यथार्हतः तेष्वात्मदेवता बुद्धिः सुतरां नृषुपाण्डव। श्रवणं कीर्तनं चास्य स्मरणं महतां गतेः सेवे जावनतिर्दास्यं सख्यमात्मसमर्पणं नृणामयं परो धर्मः सर्वेषां समुदाहृतः। त्रिंशल्लक्षणवान् राजन् सर्वात्मा येन तुष्यति संस्कारा यद्विच्छिन्नाः सद्विजो जगादयम् इज्याध्ययनदानानि विहितानि द्विजन्मनां जन्मकर्मावदातानां क्रियाश्चाश्रमचोदिताः विप्रस्याध्ययनादीनि षडन्यस्या प्रतिग्रहः। राज्ञो वृत्तिः प्रजा गोप्तुर्विप्रादवा करादिभिः वैश्यस्तु वार्तावृत्तिश्च नित्यं ब्रह्मकुलानुगः शूद्रस्य द्विजशुश्रूषा वृत्तिश्च स्वामिनो भवेत् वार्ता विचित्रा शालीनया या वर्षिलोचनं विप्रवृत्तिश्चतुर्धेयं श्रेयसी चोत्तरोत्तरा जघन्योन्नोत्तमां वृत्तिं नापदि भजेन्नरः ऋते राजन्यमापत्सु सर्वेषामपि सर्वशः ऋतामृताभ्यां जीवेत मृतेन प्रमृतेन वा सत्यानृताभ्यां जीवेत न स्ववृत्त्या कथञ्चन ऋतमुच्छ्रशीलं प्रोक्तम् अमृतं यद् याचितं मृतं तु नित्ययाञ्चा स्यात् प्रमृतं कर्षणं स्मृतं सत्यानृतं तु वाणिज्यं स्ववृत्ति
अतिनीचसेवनं वर्जयेत् तां सदा विप्रो राजनयश्च जुगुप्सितां सर्ववेदमयो विप्रः सर्वदेवमयो नृपः समोदमस्तपः शौचं सन्तोषः क्षान्तिरार्जवं ज्ञानं दयाच्युतात्मत्वं सत्यं च ब्रह्मलक्षणम् शौर्यं वीर्यं धृतिस्तेजस् त्याग आत्मजयः क्षमा ब्रह्मण्यता प्रसादश्च रक्षा च छत्रलक्षणं देवगुर्वच्युते भक्तिः त्रिवर्गपरिपोषणम् आस्तिक्यमुद्यमो नित्यं नैपुणं वैश्यलक्षणं शूद्रस्य सन्नतिः शौचं सेवा स्वामिन्यमायया अमन्त्रज्ञो ह्यस्तेयं सत्यं गोविप्ररक्षणम् स्त्रीणां च पतिदेवानां तच्छुश्रूषानुकूलता तद्बन्धुष्वनुवृत्तिश्च नित्यं तद्व्रतधारणं सम्मार्जनोपलेपाभ्यां गृहमण्डलवर्तनैः स्वयं च मण्डिता नित्यं परिमृष्टपरिच्छदा कामैरुच्चावचैः साध्वी प्रश्रयेण दमेन च वाक्यैः सत्यैः प्रियैः प्रेम्णा काले काले भजेत् पतिं सन्तुष्टा लोलुपा दक्षा धर्मज्ञा प्रियसत्यवाक् अप्रमत्ता शुचिः स्निग्धा पतिं त्वपतितं भजेत् या पतिं हरिभावेन भजेत् श्रीरिव तत्परा हरेरात्मना हरेर्लोके पत्या श्रीरिव मोदते वृत्तिः शङ्करजातीनां तत्तत्कुलकृता भवेत् आचौराणां पापानाम् अन्त्यजान्ते व्यवसायिनां प्रायः स्वभावविहितो नृणां धर्मो युगे युगे वेददृग्विः स्मृतो राजन् प्रेत्य चेह च शर्मकृत वृत्त्या स्वभावकृतया वर्तमानः स्वकर्मकृत हित्वा स्वभावजं कर्म शनैर्निर्गुणतामियात् उप्यमानं मुहुः क्षेत्रं स्वयं निर्वीयतामियात् न कल्पते पुनः श्रुत्यै उक्तं बीजं च नश्यति एवं कामाशयं चित्तं कामानामतिसेवया विरजेत यथा राजन् नाग्निवत् कामविन्दुभिः यस्य यल्लक्षणं प्रोक्तं पुंसो वर्णाभिव्यञ्जकं यदन्यत्रापि दृश्येत तत् तेनैव विनिर्दिशेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिर नारद संवादे सदाचार निर्णयो नाम 11वां अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 12वां अध्यायः। श्री नारद उवाच ब्रह्मचारी गुरुकुले वसन्दान्तो गुरोर्हितम् आचरन्दासवन्नीचो गुरौ सुदृढसौहृदः सायं प्रातरुपासीत गुरुवन्यर्कशुरोत्तमान् उभे सन्धे च यत् वाग् जपन् ब्रह्म समाहितः छन्दांसधीयेत् गुरोराहुतश्चेत् सुयन्त्रितः उपक्रमे वसाने च चरणौ शिरसा नमेत्
मेखलाजनवांसांसि जटादण्डकमण्डलून् बिभ्रयादुपवीतं च दर्भपाणिर्यथोदितं सायं प्रातश्चरेद्भैक्षं गुरुवेतन्निवेदयेत् भुञ्जीत यदनुज्ञातो नो चेदुपवसेत् क्वचित् सुशीलो मितभुग्दक्षः श्रद्धानो जितेन्द्रियः यावदर्थं व्यवहरेत् स्त्रीषु स्त्रीनिर्जितेषु च वर्जयेत् प्रमादागाथां गृहस्थो बृहदव्रतः इन्द्रियाणि प्रमाथीनि हरन्त्यपि यतेर्मनः केशप्रसाधनोन्मर्द स्नपनाभ्यञ्जनादिकम् गुरुस्त्रीभिर्युवतिभिः कारयेन्नात्मनो युवा नन्वग्निः प्रमदानां घृतकुम्भशमः पुमान् श्रुतामपि रहो जह्याद् अन्यदा यावदर्थकृत कल्पयित्वात्मना यावद् आभासमिदमीश्वरः द्वैतं तावन्न विरमेत ततो ह्यस्य विपर्ययः एतत् सर्वं गृहस्थस्य समाम्नातं यतेरपि गुरुवृत्तिर्विकल्पेन गृहस्थस्य दुर्गामिनः अंजनाभ्यञ्जनोन्मर्दस्त्रवलेखामिषं मधु स्रगन्धेलेपालङ्कारास्त्यजेयुर्ये धृतव्रताः उषित्वैवं गुरुकुले द्विजोधीत्यावबुध्य च त्रयीसाङ्गोपनिषदं यावदर्थं यथावलं दत्त्वा वरमनुज्ञातो गुरोः कामं यदीश्वरः गृहं वनं वा प्रविशेत् प्रव्रजेत् तत्र वा वसेत् अग्नौ गुरावात्मनि च सर्वभूतेष्वधोक्षजं भूतैः स्वधामभिः पश्येत् प्रविष्टं प्रविष्टवित् एवं विधो ब्रह्मचारी वानप्रस्थो यतिर्ग्रही चरन् विदितविज्ञानः परं ब्रह्माधिगच्छति वानप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मतान् यानातिष्ठन् मुनिर्गच्छेद् दृशिलोकमिहाञ्जसा न कृष्टपश्चिमस्नीयाद् कृष्टं चाप्यकालताः अग्निपक्वमथामं वा अर्कपक्वमुदाहरेत् वन्यैश्चरुपुरोडाशान् निर्वपेत् कालचोदितान् लब्धे नवेन्नाद्ये पुराणं तु परित्यजेत् अग्न्यर्थमेव शरणम् उट्टजं वाद्रिकन्दरां श्रयेत् वायवग्निवर्षा कतिपसाट् स्वयं केशरोमन्खश्मश्रुम्लानि जटिलो दधत् कमण्डलवजिने दण्डवल्कलाग्निपरिच्छदान् चरेद्वने द्वादशाब्दानष्टौ वा चतुरो मुनिः द्वावेकं वा यथा बुद्धिर्न विपद्येत कृच्छ्रतः यदा कल्पः स्वक्रियायां व्याधिभिर्जरयाथवा आन्वीक्षिक्यां वा विद्यायां कुर्यादनशनादिकम् आत्मन्यग्नीन् समारोप्ये आत्ममतां कारणेषु न्यसेत् सम्यक् सङ्घातं तु यथार्हतः खेखानि वायो निःश्वासांस्तेजस्युष्णं
तेजस्युष्माणमात्मवान् अप्स्वश्रकलेशं पूयानि चितौ शेषं यथोद्भवं वाचमग्नौ सव्यक्तव्याम् इन्द्रे शिल्पं करावपि पदानि गत्या वयसि रत्योपस्थं प्रजापतौ मृत्युपायुं विसर्गं च यथास्थानं विनिर्दिशेत् दिक्षु श्रोत्रं सनादेन स्पर्शमध्यात्मनि त्वचं रूपाणि चक्षुषा राजन् ज्योतिष्यभिनिवेशेत् अप्सु प्रचेतसां जिह्वां धैर्ये घ्राणं चितौ न्यसेत् मनोरथैश्चन्द्रे बुद्धिं बोध्यैः कवौ परे कर्माण्यध्यात्मना रुद्रे यदहं ममता क्रिया सत्त्वेन चित्तं क्षेत्रज्ञे गुणैर्वैकारकं परे अप्सु क्षितिमपो ज्योतिष्यदो वायौ नभस्यमुं कूटस्थे तच्च महति तद्व्यक्तेक्षरे च तत् इत्यक्षरतयात्मानं चिन्मात्रं वशेषितं ज्ञात्वाद्वयोऽथ विरमेद दग्धयोनिर्वाणलः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिर नारद संवादे सदाचार निर्णयो नाम 12वाध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्।